ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं चतुस्सप्ततितमं दशकं भगवतो मथुरापुरी प्रवेशवर्णनम्। सम्प्राप्तो मथुरान् दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहिताशनः सखिजनैर्यातः पुरीमीक्षितुम् प्रापो राजपतन् चिरश्रुतिधृतव्यालोककौतूहल श्रीपुंसोद्यतगण्यपुण्यनिगलैराकृष्यमाणोऽनु किम् त्वत्पादद्युतिवत्सरागसुभगास्त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोलाभवदृष्टिवत् हारिण्यस्वदुरस्थलीव दयिते मन्दस्मितप्रौढिवत् नैर्मल्योल्लसिता कचौगरुचिवत् राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैर्मोदं प्रकर्षाद्भुतौ व्यालोलेषु जनेषु तत्र रजकं कञ्चित्पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसनै याहीति तेनोदितः सद्यस्तस्य करेण शीशमुहृतास् सोऽप्याप पुण्याङ्गतिम् भूयो वायकमेकमायतमतिन्तोषेण वेशोचितम् दाश्वांसं स्वपदन्निनेत सुकृतं को वेद जीवात्मनाम् मालाभिस्तवकैस्तवैरपि पुनर्मालाकृता माणितः भक्तिं तेन वृतान्दिदेशितपरा लक्ष्मीं च लक्ष्मीपते गुब्जामब्जविलोचनापति पुनर्दृष्ट्वाङ्गरागेतया दत्ते साधु किलाङ्गरागमददास्तस्या महान्तं हृदि चित्तस्तामृचुतामतः प्रतयितुं गात्रेऽपि तस्या स्फुटम् गृह्णन् मञ्जुकरेण तामुदनयस्तावज्जगत्सुन्दरी तावन्निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः यत्किञ्चित् ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकम् गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः नातिष्ठं बतः यतोऽद्य विपुला मातिव्रजामि प्रभो येष्यामीति विमुक्तयापि भगवन्नालेपदात्र्या तथा दूरात् कातरया निरीक्षितगतिस्त्वं प्राविशो गोपुरम् आघोषानुमितत्वदागममहाहर्षोल्लसद्देवकी वक्षो जप्रगलत्पयोरसमिषात् त्वत्कीर्तिरन्तर्गता आविष्टो नगरी महोत्सववतीं कोदण्डशालाव्रजन् माधुर्येण नु तेजसानुपुरुषैर्दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितौ वरधनुर्मामेति वादात् पुरः प्रागृह्णासमरोपयः किल समाक्राक्षीरभङ्क्षीरपि श्वकं सक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः चापध्वंसमहाध्वनिस्तव विभो देवानरो माञ्चयत् कंसस्यापि च वेपतुस्तदुदितः कोदण्डकण्ठध्वयी चण्डाभ्याहतरक्षिपूरुषरवै हृत्कूलितो भूत्वया शिष्टैर्दुष्टजनैश्च तुष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकाम् श्रीदाम्ना सह राधिका विरहजं खेदौ वदन् प्रस्वपन् आनन्दन्नवतारकार्यघटनात् वातेश संरक्ष माम् इति श्रीमन्नारायणीये भगवतो मथुरापुरी प्रवेशवर्णनं नाम चतुस्सप्ततितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ
पञ्चसप्ततितमं दशकम् कंसवधवर्णनम् प्रातः सन्त्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्गे राज्ञां च मञ्चानभिययुषि गते नन्दगोपेऽपि हर्म्यम् कंसे सौधाधिरूढे त्वमपि सह बलसानुगश्चारुवेशः रङ्गद्वारङ्गतो भूकुपितकुवलया पीडनागावलीढम् पापिष्टापेहि मार्गाद्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्टस्य प्रणोदादतिकजवजुषा हस्तिना गृह्यमाणः केलीमुक्तोत गोपी कुचकलशचिरस्पर्धिनः कुम्भमस्य व्याहत्यालीयता स्वञ्चरणभुवि पुनर्निर्गतो वल्गुहासी हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रम् क्रीडन्नापात्य भूमौ पुनरपि पततस्तस्य दन्तं सजीवम् मूलादुन्मूल्य तन्मूलगमहितमहामौतिकान्यात्ममित्रे प्रादास्वंहारमेभिर्ललितविरचितं राधिकायै दिशेति गृह्णानन्दन्तमंसेयुतमतहलिना रङ्गमङ्गाविशन्तम् त्वामङ्गल्याङ्गभङ्गीरभसकृतमनोलोचना वीक्ष्य लोकाः हंहो धन्यो हि नन्दो नहि पशुपालाङ्गना नो यशोदा नो धन्येक्षणा स्मस्त्रिजगति वयमेवेति सर्वे शशंसुः पूर्णं ब्रह्मैव साक्षान्निरवधि परमानन्द सान्द्रप्रकाशम् कोपेषु त्वौ वलासि न खलु बहुजनैः सावधा वेदितो भूः दृष्ट्वा तत्त्वान्तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दा विपापा सरसमभिजगुस्त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरस्तदनृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिपेदे झटितिमितो मुष्टिपातातिरूक्षम् उत्पातापातना कश्चन विविधरणान्यासतान् तत्र चित्रम् मृत्योः प्रागेव मल्लप्रभुरगमदयं भूरिशो बन्धमोक्षान् आदिक्कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीम् चाणूरन्तङ्करोद्ब्राह्मणविगलदसुं पोतयामासिथोर्व्यां पिष्टो भून्मुष्टिकोऽपि द्रुतमतहलिना नष्टशिष्टैर्दधावे कंस सौवार्यतूर्यङ्कलमतिरविदन् कार्यमार्यान् पितॄंस्तान् आहन्तु व्याप्तमूर्ते स्तव च समशिषत् दूरमुत्सारणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चन्नुदञ्चत् खड्गौ व्यावल्गदुःसङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिम् सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्यापात्ये तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा स भेजे सायुज्यं त्वद्वधोता परमपरमियौ वासना कालनेमेः तद्भ्रातृनष्टपिष्ट्वा तुतमतपितरौ सन्नमुन्नुग्रसेनं कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमञ्चोधवममरगुरोराप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान् इति श्रीमन्नारायणीये कंसवधवर्णनं नाम पञ्चसप्ततितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ षट्सप्ततितमं दशकम् उद्धवदूत्यवर्णनम्
गत्वा सान्दीपनिमत चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्या गृहीत्वा पुत्रन्नष्टय्यमनिलयनादाहृतन् दक्षिणार्थम् दत्त्वा तस्मै निजपुरमगा नादयन् पाञ्चजन्यम् स्मृत्वा स्मृत्वा पशुपसुदृशः प्रेम भारप्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोरुद्धवन्तम् किञ्चामुष्मै परमसुहृदे भक्तवर्यायतासाम् भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रतिमपि शृणुं गोकुलं प्राप्य सायं त्वद्वार्ताभिर्बहुसरमयामासनन्दै यशोदां प्रातर्दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरन् त्यक्तकार्या समीयुः दृष्ट्वा चैनं त्वदुपमलसद् वेशभूषाभिरामम् स्मृत्वा स्मृत्वा तव विलसितान्युच्चकैस्तानि रुद्धालापाः कथमपि पुनर्गद्गदा वाचमूचुः सौजन्यादि निजपरभिधामप्यलौ विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन वासौ कान्तो नगरसुदृशां हा हरे नाथपायाः आश्लेषाणाममृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहकवचसा विस्मरेत् कान्तका वा रासक्रीडालुलितललितौ विश्लतत्केशपाशम् मन्दोद्भिन्नश्रमजलकणल् लोभणीयं त्वदङ्गम् कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादात् भुवनमदन त्वत्प्रिया त्वाविलेपुः एवं प्रायैर्विवशवचनै राकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् सोतविज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिस्त्वन्मयैर्भिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यम् त्वद्वातैव प्रसरति मितः सैव चोत्स्वापलापाः चेष्टाः प्रायस्त्वदनुकृतयस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्रौ व्यमुखधदिकौ विस्मयादुद्धवोऽयं राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखि त्वत्प्रियो निर्जने माम् इत्थौ वादैररमयदयन् त्वत्प्रियामुत्पलाक्षीम् ऐष्यामिद्रागणुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वस्यादिति तव गिरा सोकरोन्निर्व्यथास्ताः एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा हिंसास्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु नित्यानन्दाकुलमुपगतं गोकुलादुद्धवन्तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामयौघात् इति श्रीमन्नारायणीये उद्धवदूत्यवर्णनं नाम षट्सप्ततितमं दशकं समाप्तं नारायण अखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ सप्तसप्ततितमं दशकं जरासन्धादियुद्धवर्णनं सैरन्ध्यास्तदनुचिरं स्मरातुरायाः यातो भूसुललितमुद्धवेन सार्धम् आवासं त्वदुपगमोत्सवं सदैव ध्यायन्त्याः प्रतिदिनवाससज्जिकायाः
उपगते त्वयि पूर्णमनोरथां प्रमदसम्भ्रमकं प्रपयोधरां विविधमाननमादधतीं मुदा रहसितां रमयां च कृशे सुखम् पृष्ठावरं पुनरसा बभृणोद्वराकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमस्त्विति वदेद्बुध एव कामम् सामीप्यमस्त्वनिशमित्यपि नाब्रवीत् किम् ततो भवान् देवनिशासु कासुचित् मृगीदृशन्तान् निभृतौ विनोदयन् अदादुपश्लोक इति श्रुतं सुतं स नारदात् सात्वततन्त्रविद्बभौ अक्रूरमन्दिरमितोऽथ बलोद्धवाभ्याम् अभ्यर्चितो बहुनुतो मुदितेन तेन येनौ विसृज्य विपिनागत पाण्डवेयवृत्तौ विवेदित तथा धृतराष्ट्रचेष्टां विगाता जामातुः परमसुहृदो भोजनृपतेः जरासन्धेरुन्धत्यनवधिरुषान्देथ मथुरां रथाद्येद्योर्लब्धैः कतिपयबलस्त्वं बलस्युतः त्रयोविंशत्यक्षौहिणी तदुपनीतं समहृताः बद्धं बलादत बलेन बलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोचितैनं निःशेष दिग्जय समाकृत विश्वसैन्यात् कोऽन्यस्ततो हि बलपौरुषवांस्तदानीं भग्नस्तलग्नहृदयोऽपि नृपैः प्रणुन्नाः युद्धं त्वया व्यदित षोडश कृत्व एवम् अक्षौहिणी शिव शिवास्य जगन्त विष्णु सम्भूय सैकनवतित्रिशतं तदानीम् अष्टादशेस्य समरे समुपेयुषि त्वं दृष्ट्वा पुरातयवनैयवनत्रिकोट्या त्वष्टाविधाप्य पुरमाशु पयोधि मध्ये तत्रातयोगबलत स्वजनाननैषीः पद्भ्यां त्वं पद्ममाली चकित इव पुरान् निर्गतो धावमानः म्लेच्छेषेणानुयातो वतसुकृतविहीनेन शैलेन्यलैषीः सुप्तेनाङ्ग्र्याहतेन तुतमतमुचुकुन्देन भस्मीकृतेऽस्मिन् भूपायास्मै गुहान्ते सुललितवपुषा तस्थिषे भक्तिभाजे ऐश्वाकोहौ विरक्तोऽस्मखिल नृपसुखे त्वत्प्रसादैककाङ्क्षी हा देवेति स्तुवन्तौ वरविततिषु तन्निःस्पृहौ वीक्ष्य हृष्यन् मुक्ते तुल्याञ्च भक्तिं धुत सकलमलां मोक्षमप्याशु दत्त्वा कार्यं हिंसा विशुद्ध्यै तपैति च तदा प्राप्तलोकप्रतीत्यै तदनु मथुरां गत्वा हत्वा च मूयवनाहृताम् गतपतिना मार्गे सैन्यैः पुरेव निवारितः चरमविजयन् दर्पायास्मै प्रदाय पलायितः जलधिनगरीयातो वातालयेश्वर पाहि माम् इति श्रीमन्नारायणीये जरासन्धादियुद्धवर्णनं नाम सप्तसप्ततितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते